अथ एकोनविंशोऽध्यायः। वृषराशेः रोहिणी नक्षत्रस्य चतुर्थचरणम्। शिव उवाच रोहिण्याश्चरणं देवी चतुर्थं साम्प्रतं शृणु। यत्कृतं सञ्चितं पूर्वम् इह जन्मनि तत्फलम्। बुद्धिशर्मा द्विजः कश्चित् अन्तर्वेद्यां बभूवः। पुरोहितो महाभ्रष्टः परपाके सदा रतः। भार्या पररता तस्य चञ्चला चपला सदा। धनं च सञ्चितं तेन प्रतिग्राहेण वै प्रिये। मरणं तस्य वै जातं पश्चात् भार्या मृता तु सा। गतोऽसौ नरके घोरे पूर्वजन्म विपाकतः। युगमेकं वरारोहे भुक्त्वा नरकयातनाम्। वृषयोनिं च सम्प्राप्तो रासभत्वं ततो लभत्। मानुषत्वं पुनर्यातो मध्यदेशे वरानने। अपुत्रता भवेत् देवी कन्यका चैव जायते। शरीरं रोग उत्पन्नः सुखं नैव प्रजायते। प्रायश्चित्तं ततो देवी प्रवक्ष्यामि वरानने। आकृष्णेति जपेन्मन्त्रं लक्ष्यं वै विधिवत् प्रिये। होमं कुर्यात् प्रयत्नेन तिलाज्यं मधुना सह। कुण्डे वै वर्तुलाकारे दशांशं तर्पणं तथा। मार्जनं तु विशेषेण ततो ब्राह्मणभोजनम्। दशवर्णाः प्रदातव्या गुडधेनुस्तथा प्रिये। शय्यां दद्यात् प्रयत्नेन विधिवत् ब्राह्मणाय च। भोजयेत् ब्राह्मणान् शुद्धान् वेदपाठरतान् प्रिये। सप्तसप्ततिसङ्ख्यान् वै दीक्षितान् शुद्धमानसान्। प्रयागे माघमासे वै प्रातस्नानां स भार्यया। एवं कृतेन सन्देहः पुत्रस्तस्य प्रजायते। रोगाः प्रमुच्यते तस्य वन्ध्यात्वं च प्रणश्यति। मृतवत्सा लभेत् पुत्रं कन्यका नैव जायते। इति एकोनविंशोऽध्यायः।